ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಈಗ ಭಗವದ್ಗೀತೆಯ ಹದಿನೆಂಟನೇ ಅಧ್ಯಾಯದ ಶ್ಲೋಕಗಳು ಒಟ್ಟು ಎಪ್ಪತ್ತೆಂಟು ಇವೆ ಅವುಗಳನ್ನು ಇಲ್ಲಿ ವಿಂಗಡವಾಗಿ ಹೇಳುತ್ತಿದ್ದೇನೆ ಅಂದರೆ ಒಂದು ಸಂಚಿಕೆ ಇನ್ನೊಂದು ಸಂಚಿಕೆ ಎರಡು ಸಂಚಿಕೆಯಲ್ಲಿ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳುವೆನು ಮೋಕ್ಷ ಸನ್ಯಾಸ ಯೋಗ ಅಥ ಅಷ್ಟದಶಾಧ್ಯಾಯ ಅರ್ಜುನ ವಾಚ ಸಂನ್ಯಾಸ್ಯ ಮಹಾಬಾಹೋ ತತ್ವಾ ವೇದಿ ಚಿ ಕೇಷ ಪೃಥ್ ಕೇಷಿ ಕೇಶಿ ನಿಶೋಧನಾ ಒಂದು ಮುಗೇತು ಶ್ರೀ ಭಗವಾನ್ ಉಚ ಎರೇದ್ದು ಕಾಮ್ಯಾಂ ಕರ್ಮಣ ಸಂನ್ಯಾಸ ಕವಯೋ ವಿದು ಸರ್ವರ್ಮತ್ಯಾಗುಸ್ಗ ವಿಚಕ್ಷಣ ಮೂರು ತಜಂ ದೋಷವದಿ

पावनानि मनीषिणा आरु एता कर्माण संगम त्यक्तिवा फ कर्तव्यानी पार्थ निश्चितं निशित मतमुत योळु नियतश संन्यास कर्मणो नोपपद्यते महोस्तश परित्यागस्तामसः परकीर्ति एंटू दुखमितेव यत्कर्म कायक्लेश त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलम् लभेत् ओम्बत्तु कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स सा त्यागः सात्विको मतः हत्तु न द्वेष्ट्यकुशलं कर्म कुशले नानुशु नानुषज्जते त्यागी सत्त्वसमाविष्टो मेधाविच्छिन्नसंशयः ह्योन्यद् न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागित्यभिधीयते हेरडु अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मण फलम्

केश् क्षे, दैवं चैवात्र पञ्चमम् हनैद् ने तु शरीरवाङ्मनो प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः हर्ने तत्रैवं सति कर्तारमात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान्न सश्यती दुर्मती हद्ंकृतो भो न लिप्यते हत् सैमा लोकान हन्ति नाध्यते हद् ज्ञान ज्ञेयं परी ज्ञाता थिविध कर्मचोदना कर्मकर्तेती कर्म त्रिविध कर्मसंग्रह हत् ज्ञान कर्मच कर्ता च త్రిదైవ గుణభేద ప్రోచతే గుణసంకానే వచ్చృణు త్యా వచ్చృణుత్య ఇప్పతు సర్వూతూ ఎనైకం భావ్యయమిక్ష అవిభక్త తజ్ఞానం తిద్ది సాత్వికం ఇప్ప పృథక్ नानाभावन्मृतद्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धिराजसं यत्तु कृष्णपदे कस्मिन् कस्मिन् कार्ये स् सक्तमहेतुकं हैतुकम् आतत्वार्थवलब्धं च तत्तामसमुदावृतं नियतं सङ्ग्रहितमरागद्वेषतः कृतम् अफलप्रेप्सु कर्म यत्त यत्तु कर्म यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतं इप्तैद अनुबन्धं क्षयं हिंसामन वेक्ष च पौरुषं मोहदारभ्यते कर्म

कार्यकारे भया भये बंधम मोक्षम च या व्यक्ति बुद्धि ही सापार्थ सात्विकी मूवत्तोंदु यया धर्मम धर्मम च कार्यम च कार्यमेव च अयथा वक्त्र जान्याति बुद्धि सापार्थ राजसी मूवत्तेरडु अधर्मम धर्ममिति न्यामान्यते तमसावृता सर्वापरीतामसी मूवत्मूर धृतिया यारयते मन प्राणेन्द्रियक्रियाे न व्यपिचारिण्या सात्की सात्विकी यया तो धर्मकर्मा धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृती सा पार्थराजसि मूवत्तैदु यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति धर्मेधा धृती सा पार्थतामसि मूवत्तारु सुखं त्विदानि त्रिविधं शृणु मे भरतर्षवः अभ्यासार्द्रमते यत्र दुःखां तं च निगच्छति मूव यत्तदग्रे विषमिव పరిణామే మృతోపమం తత్సుకం సాత్వికం ప్రోక్తమాత్మర్ప్రసాదం మూవెంటు విషేంద్రియ సంయోగా మృతోపమం పరిణామే విషమీవ త రాజ సంవత్వత్తుగ్రే జానుబందే చ సుఖం మోవనమాత్మన నిద్రాలస్ ప్రమాదోత్తం

कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तप शौचं क्षान्तिराजन् रार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं नलवत्मूरु शौर्यं तेजोधृति द्राक्षं युद्धे चाप्यपलायनं दानमीश्वरभावश्च ಕ್ಷಾತ್ರಂ ಕರ್ಮ ಸ್ವಭಾವ ಜಂ ಇಲ್ಲಿಗೆ ನಲವತ್ತ್ಮೂರು ಶ್ಲೋಕಗಳನ್ನು ಹೇಳೇನೆ ಹೇಳಿದ್ದೇನೆ ಮುಂದಿನ ಸಂಚಿಕೆಯಲ್ಲಿ ಮುಂದಿನ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳುವೆನು ಧನ್ಯವಾದಗಳು